सचन्द्रकुमुदं रम्यं शार्ङ्गकारण्डवं शुभं दिश्यश्रवणकादम्बमभ्रशैवालशात्वरं पुनर्वसुमहामीनं लोहिताङ्गमहाग्रहम् ऐरावतमहाद्वीपं स्वातिहंस विलोलितं वादसङ्गादजालोर्मीर्चन्द्रांशुशिशिराम्बुमत्भुजङ्गयश गन्धर्व प्रबुद्धकमलोद्बलं हनुमान् मारुतगतिर्महानौरिव सागरम् अपारमपरिश्रान्त बुब्लुवे गगनान्नवम् क्रसमान इवाकाशं दारादिपं मिवोल्लिकन् हरन्निव शनक्षत्रं गगनं सार्गमण्डलं मारुतस्यात्मज श्रीमान् कपिर्व्योम शरो महान् हनुमान् मेघजालानि विकर्षन्निव गच्छति पाण्डारारुणवर्णानि नीलमाञ्जिष्टकानि च हरिदारुणवर्णानि महाप्राणीशगाशिरे प्रफिन्न प्रजलानि निष्क्रांश्च पुनः पुनः प्रचन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते विविधा प्रगणाभन्न गोचारो धवलाम्बरः दृश्यादृश्य धनुर्वीरस्तदा चन्द्रायतेऽम्बरे दार्श्याय मानो गगने बाबसे वायुनन्दनः धारयन्मेघवृन्दानि निष्पदंश्च पुनः पुनः न तन्नादेन महता मेघस्वनमहास्वनः